ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणं पठन्तः स्मः। तद्धितेषु अपि रक्ताद्यर्थकाः प्रत्ययाः अस्माभिः पठ्यमानाः वर्तन्ते। रक्ताद्यर्थकप्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् नवमे पाठे अस्माभिः सास्यदेवता इति सूत्रगतः विचारः कृतः। तत्र देवताशब्दविषये अस्माभिः कश्चन विशेषः ज्ञातः। नाम द्विधा तत्र देवताशब्दः अत्र गृहीतुं शक्यते। तत्र त्यज्यमानद्रव्ये उद्देश्यविशेषः यः भवति सः देवता भवति। मन्त्रस्तुत्या चापि यः स्तूयते अथवा मन्त्रद्वारा यस्य स्तुतिः क्रियते सोऽपि देवता भवति। तत्र द्वयोः अपि देवतार्थयोः क्रमशः अस्माभिः ऐन्द्रो देवता अस्य इति ऐन्द्रं हविः इत्येकं रूपं, पाशुपतं बार्हस्पतम् इति द्वयमपि, किञ्च द्वितीये अर्थे ऐन्द्रो मन्त्रः इत्यपि रूपम् अस्माभिः साधितम्। तत्र आग्नेयो वै ब्राह्मणो देवतया इत्यत्र तु शैशिकार्थो भवति। सर्वत्राग्निकलिभ्यां ढग् वक्तव्यः इत्यनेन तत्र ढग् एव भवति। अतः तत्र अग्निर्नाम यो देवताजातिविशेषः लोकवेदसिद्धः तदभिमानिकः ब्राह्मणः इति तत्र तस्य वाक्यस्य अर्थः, नाम शैशिकार्थः अपि अस्माभिः दृष्टः। यद्यपि विशेषेण शैशिकार्थास्तु अग्रे पठिष्यन्ते इति। तदनन्तरम् अस्माभिः तत्र अग्रिमं सूत्रं पठितं कस्येत् इति। कस्य इदादेशः भवति प्रत्ययसन्नियोगेन। प्रत्ययस्तु तत्र अणेव सामान्यविहितत्वात्। अतः को ब्रह्मा देवता अस्येति कायं हविः इति रूपम् अस्माभिः तत्र साधितम्। कायं हविः इति रूपसाधनवेलायां विशिष्टाः केचन विचाराः तत्र अस्माभिः विहिताः। अत्र क शब्दः अकारान्तः स्वीकृतश्चेदपि चेत् काय इति तत्र पञ्चमी, नाम काय इति शब्दस्य चतुर्थी विभक्तेः एकवचने कायाय, चतुर्थी एकवचने कायं काय अनुभ्रूहि इति। कायम् इति तु तद्धितान्तम् अस्माभिः साधितं। कायं हविः अकारान्तात्, परन्तु सः तत्र अकारान्तः शब्दः ग्राह्यः इति। अत एव तत्र प्रैषः यः वर्तते कायानुभ्रूहि इत्यादिषु कायेति चतुर्थ्यन्तमपि सङ्गच्छते इति। ततश्च तत्र किं सर्वनामसंज्ञकः किम् इति शब्दः यदि स्वीक्रियते तर्हि तत्र पक्षद्वयं पुरस्कृत्य अस्माभिः सङ्गतिः कृता। नाम तत्र सर्वनामत्वाभावात् किम् इति शब्दस्य प्रजापतिवाचकत्वादेव सर्वनामसंज्ञा न भवति इति कृत्वा तत्र स्मै आदेशः अपि ज्ञेयस्थाने न भवति। अतः किमः कः इत्यादि कृत्वा ततः परं तत्र काय इति रूपं भवितुम् अर्हति। सत्यपि सर्वादिगणे पठितत्वात्, परन्तु सर्वादिगणे पठितत्वात् अपि तत्र सर्वनामत्वाभावात्
सर्वनामसंज्ञा न भवति इत्येकः पक्षः। किञ्च तत्रैव सर्वनामकत्वं भवति इति तत्र भाष्ये नाम प्रजापतिः यः तस्य सर्वात्मकत्वेन सर्वनामत्वमपि सङ्गच्छते इति कृत्वा तथा चेत् तर्हि कस्मा अनुभ्रूहि इति अपि सम्प्रैषः युज्यते इति भाष्यप्रामाण्यात्। तत्र च प्रसङ्गवशात् विष्णुसहस्रनामस्तोत्रस्यापि तत्र केषाञ्चन प्रयोगाणां विषये प्रसङ्गानुरोधेन उक्तवान् प्रकृते ग्रन्थकारः। एवं किल नाम विश्वाय नमः विश्वस्मै नमः इति प्रयोगयोः उभयथापि सङ्गतिः उक्ता। एतावान् विषयः अस्माभिः गतपाठे पठितः तद्धितप्रकरणस्य रक्ताद्यर्थकस्य 9मे पाठे। तदिदानीं रक्ताद्यर्थकप्रकरणस्य तत्र 10मः पाठः भवति आरब्धः। अस्मिन् 10मे पाठे वयमग्रिमं सूत्रं पठिष्यामः। व्याख्यायां तावत् गतपाठस्य अन्ते पङ्क्तिः एवमासीत्। तथा च विश्वस्मै नमः विश्वाय नमः इत्यादि प्रयोज्यम् इत्यास्तां प्रासङ्गिकम् इति। प्रासङ्गिकः विषयः एषः अत्र प्रसङ्गानुरोधेन अत्र उक्तः, यद्यपि मूले अयं विषयः नास्ति, परन्तु प्रसङ्गानुरोधेन सम्बन्धौचित्यञ्च पुरस्कृत्य इत्थम् उक्तवान् इति। समीचीनम्। इदानीं प्रकृतं कथयति, अर्थात् अग्रे तत्र प्रकरणे एव प्रकरणस्थं सूत्रं कथयति। अष्टाध्यायीस्थं सूत्रम् आदाय कथयति अग्रिमं सूत्रं तत्र भवति शुक्राद्घन् इति। तत्र सूत्रे 2 पदे स्तः शुक्रात् इति एकं, घन् इति च अपरम्। शुक्रात् इत्यत्र पञ्चमी विभक्तिः एकवचनं च वर्तते, घन् इत्यत्र तु प्रथमान्तं वर्तते। समीचीनम्। तत्र सास्य देवता तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि लभ्यते। तदेव शेषपूरणेन सूत्रं कथयति व्याख्याता अपि। व्याख्याता एव कथयति, मूले तु साक्षात् उदाहरणमेव उक्तं। किं कथयति? सास्य देवता इत्यर्थे इति शेषः। तत्र शुक्रः देवता अस्य हविषः इति शुक्रियं हविः। तत्र शुक्र इत्यस्मात् शब्दात् शुक्रात् घन् इत्यनेन सूत्रेण घन् इति आदेशो भवति। घनः घ अवशिष्यते। आदिवृद्ध्यर्थं निमित्तं तस्मिन् किमपि नास्ति। नकारस्य इति संज्ञा भवति। नित्करणं तु स्वरविशेषार्थं, स्वरव्यवस्थाविशेषार्थं। ततश्च आयनेयीनीयः फडखचगां प्रत्ययादीनाम् इत्यनेन सूत्रेण तस्य घकारस्य स्थाने इयादेशः। अतः तत्र घवर्णस्य स्थाने एव भवति। घकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। अतः शुक्र इय भत्वात् रेफोत्तरवर्तिनः अकारस्य लोपः शुक्र इय शुक्रिय सुप्रत्ययः सस्यरुत्वे विसर्गे सति शुक्रियं किम् इदं हविः इत्यर्थः। एतावान् एव विशेषः अस्मिन् तत्र सूत्रे वर्तते। शुक्रशब्दस्य च विशिष्टाः अर्थाः तत्र अस्माभिः वैदिकवाङ्मये द्रष्टुं शक्यन्ते। यास्कप्रणीतेषु शब्दकोशे निघण्टौ निरुक्ते वा अस्तु। ततः च
अग्रिमं एतावान् विशेषः एतत् सूत्रगतः सम्पन्नः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं तत्र भवति सूत्रम् अपोनप्तृभ्यां घः इति। तत्र प्रथमं पदं भवति अपोनप्तृभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। समीचीनं। खः इति प्रथमान्तं भवति। तत्र किं किम् अनुवर्तते इति चेत् सास्य देवता तद्धिताः ज्ञाप्रातिपदिकात्, अपि च प्रत्ययः परश्च एतत् सर्वम् अनुवर्तते। अस्तु, प्रथमं पदम् अस्ति खलु सूत्रे किम् अपोनप्तृभ्याम् इति। एतस्य कथं विग्रहः तज्ज्ञातव्यम्। तत्र उच्यते अपोनपात् अपान्नपात्। एतौ तकारान्तौ द्वौ शब्दौ स्तः कौचित्। किम् अपोनपात् अपान्नपात्। तयोः प्रत्ययसंनियोगेन अस्मादेव सूत्रनिर्देशात् ऋकारान्तत्वं निपात्यते। सम्यक्। नाम यदा प्रत्ययः क्रियते तदा अपोनपात् इति शब्दः वर्तते यः, अपान्नपात् इति च यः शब्दः वर्तते, तयोः ऋकारान्तत्वं निपात्यते। पश्यन्तु, व्याख्याता किं कथयति, बालमनोरमाकारमपि पश्यन्तु। घप्रत्ययसंनियोगेन, एवं किल, घप्रत्ययसंनियोगेन इति उच्यते यदि, तर्हि गतसूत्रात् घ इत्यस्यापि अनुवर्तनं भवेत् खलु। वा न वा? नैव क्षन्तव्यः। घ तु अत्रैव अस्ति। अहमेव भ्रान्तः। अपोनप्तृभ्यां घ इति खलु समग्रं सूत्रम्। तर्हि प्रथमस्य पदस्य तत्र पदच्छेदः द्रष्टव्यः अस्ति। अपोनप्तृच सूत्रार्थं तु पश्चात् द्रक्ष्यामः। अपोनप्तृच अपान्नप्तृच, तयोः इतरेतरयोगद्वन्द्वः भवति। अपोनप्तृपान्नप्तारौ अथवा अपोनप्तृपान्नप्तरौ इति किमपि वक्तव्यम्। वस्तुतः अपोनप्तृपान्नप्तारौ इत्येव वक्तव्यं। नप्तानप्तारौ नप्तारः इति तत्र श्रवणं यथा भवति तद्वत्। अप्तृन् इत्यत्र च चर्चितस्य सिद्धान्तस्य अनुसारेण भवतु। ताभ्याम् अपोनप्तृभ्याम् इति एवं विग्रहः कर्तव्यः। सम्यक्। घ इति तु अस्मिन् सूत्रे एव वर्तते। तर्हि तत्र मूले वयं पश्यामः चेत् सूत्रार्थः तथा नोक्तः, परन्तु तस्य सूत्रस्य प्रयोजनं तु सर्वम् उक्तम्, उदाहरणानि अपि दत्तानि, परन्तु सूत्रार्थः अस्माभिः अवगन्तव्यः। तत्र व्याख्यातारं पश्यन्तु किं कथयति। घप्रत्ययसंनियोगेन अपोनपात् शब्दस्य अपोनप्तृभावः अपान्नपात् शब्दस्य अपान्नप्तृभावश्च निपात्यते इत्यर्थः। नाम निपातनम् इदं वर्तते। तत्र नाम भवन्तः एतत् चिन्तयेयुः, नाम प्रकृते सूत्रे ययोः स्थाने एतौ निपात्येते,
तौकौ अपोनपात् इति एकः शब्दः, अपान्नपात् इति च अपरः शब्दः। इत्यनयोः स्थाने निपात्येते इति खलु उच्यते। तर्हि ययोः स्थाने निपातनं कर्तव्यं वर्तते, तयोः तु अत्र उल्लेखः न दृश्यते सूत्रे। अत्र तु ययोः निपातनं कर्तव्यं वर्तते, तयोः एव उल्लेखः सूत्रे दृश्यमानः वर्तते इति चेत् आभ्याम् एव स्थानिनामपि आक्षेपः क्रियते। नाम अनयोः प्रकृते पाठद्वारा स्थानिनौ अपि आक्षेपात् लभ्यन्ते इत्यर्थः। साक्षात् तथैव यथा भवन्तः शब्दाधिकारप्रकरणे स्मरेयुः, तत्र अस्माभिः पठितमासीत् तन्नाम एकं सूत्रं पद्दन्नो मासन्नषदन् योषन् दोषन् किञ्चकन्नुदन्नासन् छस्प्रभृतिषु। तत्र आदेशाः एव सन्ति। पद् इति आदेशः, पद् इति आदेशः कस्य स्थाने इति तु नोक्तं खलु। इति चेत् पद् इति शब्देन तद् आदेशेन, आदेशद्वारा एव तस्य स्थानी तत्र आक्षिप्यते, तत् किञ्चित् तत्सदृशः द्रष्टुं श्रोतुं वा। सम्यक्। अतः प्रकृतेपि तथैव तत्र पादादयः स्थानिनः न पठिताः, पदादयः आदेशाः एव पठिताः। तद्वत् अत्रापि। अस्तु, तर्हि सूत्रार्थे पुनः चिन्तनम् एकवारं कुर्वन्तु। किमुच्यते? घप्रत्ययसंनियोगेन अपोनपात् शब्दस्य, अपोनपात् इति यः शब्दः अस्ति तस्य स्थाने अपोनप्तृभावः, अपान्नपात् शब्दस्य स्थाने अपान्नप्तृभावः च निपात्यते इत्यर्थः। सम्यक्। तर्हि सूत्रं पश्यामः, तत्र सूत्रार्थं पश्यामः। अपोनप्त्रियम् अपान्नप्त्रियम् इति उदाहरणद्वयं। सम्यक्। तत्र विग्रहः कथं कर्तव्यः? तत्र अपोनपात् अपि च अपान्नपात् देवता यस्य हविषः, एवं खलु? तद्हविः अपोनप्त्रियम् इति अपान्नप्त्रियम् इति च। तर्हि अत्र मूलशब्दः कः? प्रथमे प्रयोगे अपोनप्त्रियम् इत्यत्र मूलशब्दः कः? अपोनपात् इति। सुप्रत्ययः प्रथमान्तात् प्रकृते अपोनप्तृपान्नप्तृभ्यां घ इत्यनेन सूत्रेण घ प्रत्ययः। अपि च प्रकृतेः स्थाने, प्रकृतिः का? अपोनपात् इति प्रकृतेः स्थाने अपोनप्तृ इति आदेशः निपात्यते, अथवा अपोनप्तृभावः निपात्यते। एवमेव अपान्नपात् इत्यस्मात् सूत्रात् तत्र क्षन्तव्यः इत्यस्मात् शब्दात् घप्रत्ययसंनियोगेन अथवा घप्रत्यये परतः तस्य स्थाने अपान्नप्तृ इति आदेशः निपात्यते। सम्यक्। तर्हि उभयत्रापि युगपत्स्थितिं चिन्तयन्तु। अपोनप्तृ इत्यस्मात् घप्रत्ययः, तस्य इ आदेशः। अपान्नप्तृ इत्यस्मात् घप्रत्ययः, तस्य इ आदेशः। अपोनप्तृ इय, अपान्नप्तृ इय इत्यवस्थायां ऋवर्णः यः वर्तते तस्य स्थाने रेफः। अपोनप्तृ इय अपोनप्त्रिय, अपान्नप्तृ इय अपान्नप्त्रिय। ततः सुप्रत्ययः अं च भवति तस्य स्थाने पूर्वरूपादिकं कृत्वा अपोनप्त्रियम् अपान्नप्त्रियम् इति रूपद्वयं सिद्धं भवति। सम्यक्। पक्षे न, पक्षः कोऽपि नास्ति। अग्रे किं कथयति? अपोनपात् अपान्नपात् च देवता। एवं नाम तत्र यागेषु देवताविशेषः एषः कः? अपोनपात् इति अपान्नपात् इति च। अग्रे कथयति प्रत्ययसंनियोगेन तु
उक्तं रूपं निपात्यते। प्रत्ययसंनियोगे सत्येव प्रत्ययश्च कदा कस्मिन् अर्थे लभ्यते? प्रत्ययः सास्य देवता इत्यस्मिन् अर्थे लभ्यते। अतः प्रत्ययसंनियोगः यत्र नास्ति, नाम सास्य देवता इत्यस्मिन् अर्थे प्रत्ययः यत्र नायातः तत्र तु अपोनपात् अपान्नपात् इति मूलशब्दः एव तत्र तकारान्तः दृश्यते श्रोष्यते च, तत्र प्रमाणं ददाति। अत एव अपोनपाते अपान्नपाते अनुब्रूहि इति प्रैषः तत्र यागेषु एतादृशः प्रैषः श्रूयते। तस्मिन् अपोनपाते इति प्रयोगः स च चतुर्थ्यन्तः प्रयोगः। यथा काय अनुब्रूहि, कः अस्ति तस्मै अनुब्रूहि, तद्वदत्रापि अपोनपात् अस्ति तस्मै अनुब्रूहि, अथवा अपान्नपात् अस्ति तस्मै अनुब्रूहि, एवं रीत्या प्रैषः क्रियते इत्यर्थः यागादिषु। अतः एव अपोनपाते, यथा जगत् इत्यस्य जगते, अपान्नपात् इत्यस्यापि अपान्नपाते, एवं चतुर्थ्यन्तं तत्र श्रूयते। तत्र प्रत्ययसंनियोगः नास्ति इति कृत्वा एव द्वयोः तयोः शब्दयोः स्थाने अपोनप्तृ अथवा अपान्नप्तृ इति भावः नैव निपात्यते, नाम अयम् आदेशः नैव निपात्यते इति अर्थः। एवं खलु? एतावान् विशेषः तत्र अपोनप्तृपान्नप्तृभ्यां घः इति सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। तत्र अग्रिमं भवति सूत्रं छ च इति। छ च इत्यस्मिन् सूत्रे तत्र द्वे पदे स्तः। छ इति एकं पदं, च इति अपरं पदं। छ इति प्रथमं पदं लुप्तसप्तमीकं वर्तते, नाम सप्तम्याः तत्र लुक् अस्ति। च इति तु अव्ययपदं वर्तते। तत्र गतसूत्रात् अपोनप्तृपान्नप्तृभ्याम् इति अनुवर्तते। सास्य देवता तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकमपि सर्वम् अत्र लभ्यते। समीचीनम्। मूले गतसूत्रे या पङ्क्तिः आसीत् खलु, अत एव तत्र व्याख्याता किं कथयति? घप्रत्ययसंनियोगेनैव उक्तादेशविधेः इत्यर्थः। अत्र घप्रत्ययाभावान् नोक्तादेशौ इति भावः। अस्तु, अस्य व्याख्यानं कृतमेव। यद्व्याख्यानम् अस्माभिः कृतम् अथवा व्याख्यात्रा यदुक्तं तदेव अस्माभिः व्याख्यातं, नास्ति तत्र क्लेशः। अस्तु, छ इत्यत्रैव बुद्धिं कुर्मः। आम्, तर्हि तत्र सर्वम् अनुवर्तनादिकं दृष्टम्। अग्रे कथयति, व्याख्यातारं पश्यन्तु। उक्तविषये झोपि इत्यर्थः। किमपि नास्ति, अस्माभिः अपोनप्तृपान्नप्तृभ्यां घः इति सूत्रे घ प्रत्ययः पठितः खलु, तत्र छ प्रत्ययोऽपि भवति इत्यर्थः इति। अतः तत्र घप्रत्यये घन छ प्रत्ययोऽपि भवति। अतः छ प्रत्ययपक्षे अपि तत्र प्रत्ययः भवति इत्यर्थः। तर्हि तत्र उच्यते उक्तविषये तत् ननु, पूर्वपक्षः कश्चन अस्ति, ननु अपोनप्तृपान्नप्तृभ्यां गच्छौ इत्येव अस्तु। एवं खलु? सूत्रद्वयस्य का वा अपेक्षा? अपोनप्तृपान्नप्तृभ्यां गच्छौ। किमर्थं सूत्रद्वयं कृतं? तत्र समाधानं ददाति, तदाह योगविभाग इति। अर्थात् तत्र छ च
अग्रे कथयति योगविभागः यथासङ्ख्यनिवृत्त्यर्थः इति। अयं योगविभागः सूत्रं विभज्य यद् उक्तं सूत्रकारेण, नाम एकमेव सूत्रं न पठितं, तत्र यथासङ्ख्यनिवृत्त्यर्थम्। अन्यथा अपोनप्त्रपानप्तृभ्यां घः अपोनप्त्रपानप्तृभ्यां घच्छौ इति यदि सूत्रं करोति स्म तर्हि अपोनप्तृ इत्यस्मात् घ प्रत्ययः भवति स्म, अपोनपात् इत्यस्मात् घ प्रत्ययः भवति स्म, अपोनप्तृ इति आदेशश्च। अपान्नपात् इत्यस्मात् छ प्रत्ययः भवति स्म, अपान्नप्तृ इति आदेशश्च। परन्तु अस्माकं कृते तु अपोनप्तृपान्नप्तृभ्याम् इति उभाभ्यामपि शब्दाभ्यां घ प्रत्ययः अपि अपेक्षितः, छ प्रत्ययोऽपि अपेक्षितः। अतः उभाभ्यां प्रत्ययद्वयस्यापि प्रवृत्तिः भवतु, तदर्थं तत्र सूत्रं विभज्य उक्तं सूत्रकारेण। सम्यक्। अतः तत्र अपोनप्त्रियम् अपान्नप्त्रियम् अपोनप्त्रीयम् अपान्नप्त्रीयम् इति चत्वारि रूपाणि लभ्यन्ते सूत्रद्वयेन। सम्यक्। तर्हि अपोनपात् इत्यस्मात् छ प्रत्ययः, अपान्नपात् इत्यस्मात् छ प्रत्ययः, आयनीयः इत्यनेन सूत्रेण छ स्थाने ईयादेशे सति तत्र अपान्नप्तृ तदेव ऋवर्णस्य च तत्र यणि सति ऋवर्णः कदा लभ्यते, यदा अपोनपात् अपान्नपात् अनयोः स्थाने अपोनप्तृ अपान्नप्तृ इति आदेशः क्रियते। स च आदेशः प्रत्ययसंयोगे एव सम्भवति इत्यपि अस्माभिः पठितम्। समीचीनम्। अतः तत्र ईय इत्यत्र दीर्घः ईकारः वर्तते इति कृत्वा अपोनप्त्रीयम् अपान्नप्त्रीयम् इत्येवं रीत्या प्रयोगाः श्रूयन्ते। अतः चत्वारः प्रयोगाः लब्धाः। अपोनप्त्रियम् अपान्नप्त्रियम् अपोनप्त्रीयम् अपान्नप्त्रीयम् इति। समीचीनम्। इति येषु प्रयोगेषु अथवा छ च इत्यस्मिन् सूत्रे अस्ति कश्चन विशेषः। व्याख्याता किं कथयति अग्रे तत् पश्यामः। कथयति पैङ्गाक्षिपुत्रीयम् इति। तत्र वार्तिकमेकं वर्तते, पश्यन्तु। छ प्रकरणे पैङ्गाक्षीपुत्रादिभ्य उपसङ्ख्यानं तत्र पादटिप्पणीकारः कथयति, नाम सम्पादकः कथयति मम पुस्तकस्य, तेन अयं पाठः कोष्ठके स्वीकृतः वर्तते। कुतः आरभ्य? छ प्रकरणे इत्यतः आरभ्य उपसङ्ख्यानम्, अर्थात् वार्तिकम् एव कोष्ठे स्वीकृतं वर्तते इत्यर्थः। तत्र कथयति कोष्ठकान्तर्गतः पाठः बहुत्र मूले नोपलभ्यते। मूले अस्य दर्शनं न भवति। बालमनोरमानुरोधादिह स्थाप्यते, नाम बालमनोरमा व्याख्यात्रा सः पाठः अनुमतः, तर्हि कः भावः तस्य समये अथवा तस्य पुरतः विद्यमाने कौमुदीग्रन्थे मूले अपि अयं पाठः आसीत्। एवं खलु? आम्, अयं विषयः भाष्ये उक्तो वा न वा तत्तु द्रष्टव्यं। यदि भाष्ये न उक्तः तर्हि त्याज्यं, यदि भाष्ये उक्तः तर्हि तु ग्राह्यं। तर्हि तु बालमनोरमापाठः अपि सङ्गतः भाति। अतः एतत् सूत्रगतं भाष्यमपि एकवारं द्रष्टव्यम्। ततः अस्तु, किं कथयति वार्तिकं किं कथयति? च प्रकरणे पैङ्गाक्षिपुत्रादिभ्यो उपसङ्ख्यानम्। तत्र वार्तिकस्य पदच्छेदं पश्यामः। च प्रकरणे तत्र छस्य प्रकरणं छ प्रकरणम् इति। छ प्रकरणं प्रकृते प्रचलति खलु, छ च इति सूत्रे।
पैङ्गाक्षिपुत्रादिभ्यः नाम पैङ्गाक्षिपुत्रः आदौ येषां ते पैङ्गाक्षिपुत्रादयः तेभ्यः पैङ्गाक्षिपुत्रादिभ्यः उपसङ्ख्यानम् इति प्रथमान्तं भवति। सम्यक् नाम तत्र अस्मिन् छप्रकरणे सति सास्यदेवता इत्यस्मिन् अर्थे पैङ्गाक्षिपुत्रे गणपतितेभ्यः शब्देभ्यः अपि छप्रकरणस्य उपसङ्ख्यानम् अथवा छप्रत्ययस्य उपसङ्ख्यानं वक्तव्यम् इत्यर्थः। सम्यक् तत्र पैङ्गाक्षि नाम इदं वार्तिकमिति कृत्वा पैङ्गाक्षिपुत्रादिगणे के शब्दाः स्युः इति तु प्रकृते प्रदत्तानि उदाहरणानि दृष्ट्वा एव ज्ञातव्यम्। अथवा सद्यः यानि उदाहरणानि लब्धानि वर्तन्ते तत्सम्बद्धाः शब्दाः एव पैङ्गाक्षिपुत्रादिगणे वर्तन्ते इत्येव तत्र मन्तव्यं। यतः गणपाठकाराः तु तत्र सूत्रकारः भवति नाम पाणिनिः भवति, आचार्यः पाणिनिः भवति। वार्तिककारेण गणपाठाः लिखिताः ते अस्माभिः तस्य अभिप्रायं दृष्ट्वा ज्ञातव्यं भवति। परन्तु इदं वार्तिकत्वेन पठितम् अपि अस्ति वा न वा इत्यत्र तु भाष्यं प्रमाणम्, अतः भाष्यं द्रष्टव्यं। तथापि बालमनोरमानुरोधेन वयम् एतं पाठं पठन्तः स्मः इति कृत्वा तत्र पठनीयं। परन्तु अन्येषु पुस्तकेषु इदं वचनं दृश्यमानम् अस्ति इति कृत्वा नाम द्वित्रेषु पाठेषु इदं वचनं दृश्यमानम् अस्ति इति कृत्वा कदाचित् भाष्यसम्मतः एव अयं विषयः स्यात्। सम्यक् अस्तु। तर्हि उदाहरणं साधनीयं वर्तते पैङ्गाक्षीपुत्रीयम् इति एकं, तारणबिन्दवीयम् इति च अपरम्। तत्र पैङ्गाक्षीपुत्रीयम् इत्यस्य विग्रहः क्रियते। पैङ्गाक्षीपुत्रो देवता अस्य इति विग्रहः। सम्यक् तर्हि अस्मिन् अर्थे पैङ्गाक्षीपुत्र इत्यस्मात् शब्दात् छप्रत्ययः भवति। तस्य ईयादेशः पैङ्गाक्षीपुत्र इत्यत्र यः अन्त्यः अकारः तस्य यस्य इति इत्यनेन लोपः पैङ्गाक्षीपुत्र ईय पैङ्गाक्षीपुत्रीय। ततः सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं पैङ्गाक्षीपुत्रीयम् इति। किं हविः वा अथवा यत्किमपि। सम्यक् पैङ्गाक्षिपुत्रः इति कस्य देवस्य नाम अथवा क्व तत् सङ्कीर्त्यते, क्व तस्य प्रसङ्गः एतदर्थं तु वैदिकयागविधानं तत्र अस्माभिः विस्तरेण ज्ञातव्यं स्यात् भवतु नाम, अथवा मीमांसाग्रन्थेषु अपि कदाचित् स्यात्। अस्तु, द्वितीयम् उदाहरणं दत्तं तारणबिन्दवीयम्। आमां तारणबिन्दवीयम् इति। कथं विग्रहः? व्याख्याता तत्र कथयति। तारणबिन्दुः देवता अस्य इति विग्रहः। सम्यक् तर्हि तारणबिन्दु इत्यस्मात् शब्दात् छप्रत्ययः तस्य ईयादेशः तारणबिन्दु ईय। ओर्गुणः इत्यनेन बिन्दु इत्यस्य उकारस्य ओकारः तारणबिन्दो ईय। अवादेशः तारणबिन्दवीय, तारणबिन्दव ईय मेलनेन तारणबिन्दवीय। सुप्रत्ययः तस्य अमादेशः पूर्वरूपं तारणबिन्दवीयम् इति रूपं सिद्धं भवति। समीचीनम् इति एतद्वार्तिकगतः विशेषः। सम्यक् इदानीम् अग्रे वार्तिकान्तरम् अत्र वर्तते। वार्तिकम् इत्थं भवति। शतरुद्रात् खच। कः अर्थः वार्तिकस्य? शतरुद्र इत्यस्मात् शतरुद्र इति देवः। शतरुद्र इत्यस्मात् सूत्रात् खप्रत्ययः भवति, छप्रत्ययोऽपि भवति। कथयति अग्रे तत्रैव मूले चाच्छः चकारात् छोऽपि भवति। सः छः सूत्रात् गृह्यते छच इत्यस्मात्।
व्याख्याता कथयति वार्तिकमिदं मूले विग्रहः प्रदत्तः पश्यन्तु शतं रुद्राः देवताः अस्य इति शतरुद्रीयम् एवं किल तत्र रुद्रशब्दस्यापि विशिष्टः अर्थः वैदिके वाङ्मये भवति लोके चापि अस्य भिन्नाः अर्थाः सन्ति अतः यागादिषु वैदिकार्थं गृहीत्वा तत्र शतं रुद्राः अस्य देवताः अस्य हविषः अतः तादृशम् इदं हविः अथवा यत्किमपि द्रव्यं त्यज्यमानम् अर्थात् समर्प्यमाणं यत्किमपि द्रव्यं तस्य देवताः शतरुद्राः वर्तन्ते इति कृत्वा तत्र शतरुद्रियम् इति रूपद्वयं भवति व्याख्याता कथयति शतरुद्रियम् इति घस्य इयादेशः नाम शतरुद्रात् खच इत्यनेन सूत्रेण घ प्रत्यये पक्षे तस्य इयादेशः भत्वात् अलोपः शतरुद्रिय सु अं पूर्वरूपं शतरुद्रियम् इति रूपं सिद्ध्यति पक्षे तु शतरुद्रीयम् इति नाम छ प्रत्ययः यस्मिन् पक्षे भवति तत्र ईय इति आदेशो भवति अतः शतरुद्र ईय शतरुद्र इत्यत्र अकारः लुप्यते शतरुद्रीय सु अं पूर्वरूपं शतरुद्रीयम् इति सिद्ध्यति इत्यर्थः समीचीनम् अग्रे उच्यते तदेव छस्य ईयादेशः इत्युक्तमेव अग्रे उच्यते व्याख्यात्र उभयत्र तद्धितार्थ इति द्विगुसमासः तद्धितार्थोत्तरपदसमाहारे च इति द्विगुसमासः शतम् इति वर्तते खलु तत्र दिक्सङ्ख्ये संज्ञायाम् इति अनुवर्तते दिक्सङ्ख्ये इत्यनयोः अनुवर्तनं भवति तद्धितार्थ इत्यत्र अतः तत्र प्रकृते तद्धितार्थे द्विगुसमासः अस्माभिः मन्तव्यः द्विगुश्च कः सङ्ख्यापूर्वो द्विगुः इत्यर्थः तत्सर्वम् अस्माभिः पठितं वर्तते अग्रे उच्यते द्विगोर्लुकनपत्ये इति लुकमाशङ्क्याः इति नाम द्विगुसमासश्चेत् तर्हि अनपत्यार्थोऽपि यत्र नास्ति अतः द्विगोर्लुकनपत्ये इति तत्र पठितं यत् पूर्वम् अस्माभिः अपत्याधिकारप्रकरणे सूत्रम् अथवा लुग्व्यवस्था पठिता या सा अत्र भवेत् खलु कुतो न भवति तर्हि न भवति तत्र उच्यते समाधानमुच्यते घच्छयोर्विधानसामर्थ्यात् इति द्विगोर्लुकनपत्ये इति न लुक् इति नाम शतरुद्रशब्दात् घप्रत्ययः छप्रत्ययश्च विहितः अतः विधानसामर्थ्यात् तयोः लुक् न भवति कुतः यदि लुगेव इष्टः स्यात् तर्हि विधानमपि कुतः आम् यदि अन्यत्रापि शतरुद्र इत्यस्मात् शब्दात् अन्यत्रापि उभयोः द्वयोः अनयोः प्रयोगः अभविष्यत् यद्यपि अस्ति एव अन्यत्रापि प्रयोगः अस्ति एव खलु अस्माभिः पूर्वं घप्रत्ययः अपोनप्तृवानप्तृभ्यां घः इत्यनेन घप्रत्ययः पठितः सास्य देवता इत्यस्मिन् अर्थे छप्रत्ययोऽपि पठितः आम् अन्यैः सूत्रैः अन्यैः वा वार्तिकैः अन्यत्र उक्तं स्यान्नाम भवतु परन्तु प्रकृते तु घप्रत्ययः छप्रत्ययश्च यः विहितः सः एतेन एव वार्तिकेन विहितः वर्तते केन शतरुद्रात् खच इदञ्च वार्तिकं शतरुद्रशब्दादेव घप्रत्ययं छप्रत्ययं च कर्तुं शक्नोति अन्यस्मात् कस्माच्चिदपि शब्दात् घप्रत्ययं छप्रत्ययं वा कर्तुं न शक्नोति इति एवं खलु अतः प्रकृते
विधानसामर्थ्यात् अनयोः विधानसामर्थ्यादेव द्विगोर्लुगनपत्ये इति न प्रवर्तते। यदि तु अनयोः एतेन एव वार्तिकेन अनयोः गच्छयोः अन्यत्रापि प्रवृत्तिः भवति स्म तर्हि द्विगोर्लुगनपत्ये इति अत्र वक्तुं शक्यते स्म। परन्तु अन्यत्र प्रवृत्तिरेव नास्ति अनयोः, प्रकृते एव प्रवृत्तिरस्ति। प्रकृतेपि यदि एतौ लुप्तौ तर्हि किं वा प्रयोजनम्? एवं खलु। तर्हि प्रकारान्तरेण अत्र देवतात्वं शतरुद्र इति शब्दस्य कथयति स्म, प्रत्ययं विना वा अथवा किमपि अन्यया व्यवस्थया। परन्तु प्रकृते अनयोः नाम अनयोः विधानं कृतं, विधानसामर्थ्यादेव द्विगोर्लुगनपत्ये इति न प्रवर्तते इति सिद्धान्तः, इति राद्धान्तः। राद्धान्तः अर्थात् सिद्धान्तः इत्येव अर्थः। राद्धृधातुः तत्र द्रष्टव्यः। अस्तु, इति एतावान् विशेषः एतत् सूत्रगतः भवति। समीचीनम्। इदानीं वयं तत्र अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं भवति तत्र एवं महेन्द्रात् घाणौ च, तत्र महेन्द्रात् इति पञ्चमीविभक्तेः एकवचनं वर्तते, घाणौ इति प्रथमाविभक्तेः द्विवचनान्तं वर्तते। तत्र तदेव सास्यदेवता इति अनुवर्तते एव खलु। सत्यं, सास्यदेवता तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वं लभ्यते। सम्यक्। घाणौ इत्यत्र इतरेतरयोगद्वन्द्वः, घश्च अणच घाणौ इति। अतः तत्र सूत्रार्थः द्रष्टव्यः। किं कथयति व्याख्याता तत् पश्यामः। साक्षात् उदाहरणमेव ददाति। भवतु मूले शेषपूर्णेन सूत्रार्थः उच्यते। किं चाच्छः नाम प्रत्ययत्रयम् अत्र भवति। महेन्द्रशब्दात् सास्यदेवता इत्यस्मिन् अर्थे तत्र घप्रत्ययः भवति, अपि च अण् अपि भवति एतेन एव सूत्रेण। पुनः अत्र च प्रत्ययः, च इति यः पठितः तस्मात् छ इत्यस्यापि अनुवर्तनम् अत्र भवति। कुतः? छ च इत्यस्मात्। आहत्य एतेन सूत्रेण त्रयः प्रत्ययाः विधीयन्ते महेन्द्र इति शब्दात्। घप्रत्ययः, छप्रत्ययः, क्षन्तव्यः, घप्रत्ययः, अणप्रत्ययः, छप्रत्ययः। अतः घाणच्छप्रत्ययेषु परतः क्रमशः अस्माभिः रूपत्रयम् अत्र महेन्द्रशब्दात् साधनीयं वर्तते। सम्यक्। किं कथयति व्याख्याता? महेन्द्रो देवता अस्य इति विग्रहः इति। नाम त्रिषु अपि रूपेषु अयमेव विग्रहः। घस्य इयादेशः, नाम आदौ घप्रत्ययः, तत्र इयादेशः आयने ईनीयः इत्यनेन। अतः महेन्द्र इय। अकारलोपः यस्येति च महेन्द्रिय सु अं पूर्वरूपादिकं विधाय महेन्द्रियम् इति रूपं सिद्ध्यति। महेन्द्रियं हविः। अग्रे कथयति माहेन्द्रमिति तत्र कथयति अणिरूपम् इति। नाम एतेनैव सूत्रेण अण इत्यपि खलु प्रत्ययः विधीयते। अतः अणिपरतः माहेन्द्रम् इति रूपं भवति इत्यर्थः। समीचीनम्। अग्रे कथयति महेन्द्रियं छस्य इयादेशः। छप्रत्ययपक्षे छकारस्य इयादेशे सति महेन्द्रियम् इति रूपं भवति इत्यर्थः। समीचीनम्। एवञ्च एतावान् विशेषः तत्र महेन्द्रात् घाणौ च इति सूत्रगतः वर्तते। अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति सोमाट्यण् इति। सोमाट्यण् इत्यत्र
पदद्वयं सोमात् इति सन्धिवशात् तत्र स्तोष्टुनाष्टुः इत्यनेन सूत्रेण, यद्यपि सूत्रं तु ष्टुनाष्टुः इत्येव, परन्तु स्तोः इति तत्र अनुवर्तते, तेन तकारस्य टकारः, अतः सोमाट्यण् तं सन्धिकार्यं वयं जानीमः एव। अतः सोमात् इत्यत्र पञ्चमी विभक्तेः एकवचनं। ट्यण् इति विधीयमानं प्रथमान्तं तस्य य अवशिष्यते। सम्यक् कथयति व्याख्याता, साक्षात् उदाहरति। मूलेऽपि नोक्तः सूत्रार्थः, यद्यपि सरलः तथापि वयम् अवश्यं तत्र कुर्यामः सूत्रार्थं। तदर्थं किम् अनुवर्तते इत्येतत् सास्य देवता इत्येव अत्रापि अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यपि आयाति। ततश्च सोमः देवता अस्य इत्यस्मिन् अर्थे सोमशब्दात् ट्यण् इति प्रत्ययो भवति इत्यर्थः। समीचीनं। तर्हि तत्र उच्यते सोमो देवता अस्य इति विग्रहः क्रियते। तर्हि अस्मिन् विग्रहे सति, नाम एवं विग्रहे सति तत्र सोमशब्दात् ट्यण् प्रत्ययः विधीयते। ट्यण् तत्र णित् वर्तते, टिदपि वर्तते, उभयत अनुबन्धद्वयस्यापि तत्र प्रयोजनं वर्तते। णित्वात् आदिवृद्धिः भवति, केन? तद्धितेषु चामादेः इत्यनेन सूत्रेण। अतः सौम य इत्यवस्थायाम् आदिवृद्धौ सौम य, वान्तो यि प्रत्यये इत्यनेन सूत्रेण सौम इत्यत्र मकारोत्तरवर्ती यः अकारः तस्य लोपः क्रियते। अतः सौम य मेलनेन सौम्य, सुप्रत्ययः तस्य अमादेशः पूर्वरूपं सौम्यम् इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततश्च कथयति व्याख्याता टित्वस्य प्रयोजनमाह, नाम टित्वं कुतः? ट्यण् इत्यत्र टित्वं कुतः, तस्य प्रयोजनं कथयति किं? टित्वाग्निबिति केन? टिड्ढाणयद्वयसजदग्निमात्रजते पुठक्टैङ्कैङ्कुरपः इत्यनेन इत्यर्थः। सौमी ऋक्, सोमः देवता अस्याः ऋचः इति विग्रहः तत्र। सम्यक्। तर्हि का स्थितिः? सोम ट्यण् आरम्भात् एवं खलु, सौम इति ट्यणि सति सौम्य इति शब्दः भवति खलु। ट्यणन्तं किं? सौम्य। तर्हि सौम्य इत्यस्मात् खलु स्त्रीत्वविवक्षायां ङि भविष्यति। अतः का स्थितिः? सौम्य इ इत्यवस्थायां यस्येति चैत्यनेन अकारलोपः, सौम्य इ, पुनः हलस्तद्धितस्य इत्यनेन यलोपः, यथा गार्गी इति साधितमासीत् खलु तद्वत्। अतः यकारलोपो भवति सौम इ सौमी इति रूपं लभ्यते। अतः एषा ऋक् सौमी वर्तते। सम्यक् इति तत्र अयं विशेषः, एतावान् विशेषः सोमाट्यण् इति सूत्रगतः। सम्यक्। इदानीं वयम् अग्रिमं सूत्रम् आरभामहे। अग्रिमं च सूत्रं भवति एवं वायुऋतुपितृषसो यत् इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। वायुऋतुपितृषसो यत्, तत्र वायुऋतुपितृषसः खलु, वायुऋतुपितृषसः इति पञ्चमी विभक्तेः एकवचनान्तम् एकं प्रथमं पदं भवति। द्वितीयं पदं यत् इति। वायुऋतुपितृषसः इत्यत्र समाहारद्वन्द्वः भवति। कथं विग्रहः एवं वायुश्च ऋतुश्च पिता च उषश्च वायुऋतुपितृषः तस्मात्
वायुवृतुपितृषुसः एवं खलु नैव समाहारद्वन्द्वे चेत् तर्हि समग्रं पदं प्रथमान्तम् एवं वक्तव्यं वायुवृतुपितृषस् तस्मात् वायुवृतुपितृषसः परन्तु वायुवृतुपितृषस् इति वक्तुं शक्यते खलु यदा सुप्रत्ययः आगमिष्यति तस्य लुक् भविष्यति तदनन्तरं सस्य ऋत्वे विसर्गे सति वायुवृतृषः इत्येव एकवचने एवं खलु उषस् इति मूलशब्दः भवति खलु तत्र अन्ते अतः भवतु नाम सास्य देवता इत्येन वर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि प्रकृते लभ्यते तत्र किं कथयति व्याख्याता तत् पश्यामः वायु ऋतु पितृ उषस् एभ्यः इत्यर्थः एभ्यः नाम तर्हि तत्र मूले साक्षात् उदाहरणानि एव दत्तानि नाम तर्हि सूत्रार्थः कथं किं कः कर्तव्यः इति चेत् एभ्यः शब्देभ्यः सास्य देवता इत्यस्मिन् अर्थे यत् इति प्रत्ययः भवति इत्यर्थः फलति सम्यक् अस्तु क्रमशः एकैकम् उदाहरणमादाय साधयामः तत्र प्रथमं रूपं वायव्यं तस्य विग्रहः कृतः वायुः देवता अस्य इति विग्रहः अस्य कस्य हविषः सर्वत्र हविः इति विशेषणं चिन्तयितुं शक्यते यद्यपि तत्तद्यागे अन्यद् अपि विशेषणं तत्र भवितुम् अर्हति सम्यक् वायु यत् अग्रे कथयति यदि ओर्गुणः नाम यति परतः ओर्गुणः इत्यनेन गुणो भवति उकारस्य ओ इति गुणो भवति इत्यर्थः वायो य वान्तो इ प्रत्यये इति अवादेशः अथवा वायव् य अन य वायव् य वायव्य इति सिद्ध्यति ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति वायव्यः इति रूपं सिद्ध्यति अग्रे एवं ऋतव्यम् इति तत्र उक्तं मूले पश्यन्तु ऋतुः देवता अस्य इति विग्रहे ऋतुशब्दात् यति सति ओर्गुणः गुणे अवादेशे च वान्तो इ प्रत्यये इत्यनेन ऋतो तत्र ऋतव्य सुप्रत्ययः अमादेशे च सति ऋतव्यम् इति रूपं सिद्ध्यति सम्यक् तत्र अग्रिमम् उदाहरणं साधनीयम् अस्माभिः पित्र्यम् इति पित्र्यम् इत्यत्र विशिष्टा व्यवस्था वक्तव्या अस्ति तस्याः विशिष्टायाः व्यवस्थायाः पठनार्थम् इदानीं सप्तमाध्यायः किञ्चित् गन्तव्यः भविष्यति सप्तमाध्यायस्थं सूत्रं रीङ्घृतः इति चतुर्थः पादः भवति 27तमं च सूत्रम् इदं भवति सम्यक् तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः सूत्रे रीङ् इति प्रथमान्तं पदं वर्तते ऋतः इति च तत्र पञ्चम्यन्तं पदं वर्तते अष्टाध्याय्यां तत्रैव भवन्तः पश्यन्ति ततः पूर्वं विद्यमानेभ्यः सूत्रेभ्यः सूत्रं भवति विद्यमानेषु सूत्रेषु सूत्रं भवति अकृतसार्वधातुकयोर्दीर्घः इति तस्मात् सूत्रात् अकृतसार्वधातुकयोः इति अनुवर्तते तत्र वयं जानीमः न कृत अकृत कृतश्च के तदपि सामान्येन परिचयः अस्ति सार्वधातुकसंज्ञा यद्यपि पठिष्यते अग्रे अस्माभिः तिंशित् सार्वधातुकं तद्भिन्नम् आर्धधातुकं भवति कृतस्तु के कृतः कृदतिङ् अस्मिन् धातोः अधिकारे तिङ् भिन्नाः कृतसंज्ञकाः भवन्ति इत्युच्यते
सम्यक्। अस्तु, तर्हि तत्र अन्यदपि अनुवर्तते। अयं यिङ् इति इत्यस्मात् सूत्रात् अयं यिङ् इति सूत्रमपि अग्रे पठिष्यते भावकर्मप्रकरणादिषु। तस्मात् सूत्रात् यि इत्यनुवर्तते। च्वौ च इत्यस्मात् च्वौ इति अनुवर्तते। अङ्गस्य च अधिकारः वर्तते। अतः सूत्रार्थः अत्र क्रियते। व्याख्याता किं कथयति तत् पश्यामः। व्याख्यातुः दर्शनमपि अपेक्षितं। किं कथयति? अङ्गस्य इत्यधिकृतम् अस्तु, ऋता विशेष्यते अस्तु, तदन्तविधिः नाम ऋदन्तम् अङ्गम् इति अथवा ऋदन्तात् अङ्गात् इति सूत्रार्थे लप्स्यते इत्यर्थः। कथयति? ङिच्च इत्यन्तादेशः नाम रीङ् इति आदेशः खलु अत्र उच्यमानः वर्तते। अतः इति अन्तादेशः नाम अन्त्यस्यैव स्थाने भविष्यति। अयमप्यन्त्यस्य एव स्यात् इति परिभाषाप्रकरणे उक्तत्वात्। ततः कथयति यस्येति च इति ईकारलोपः। एवं खलु, नाम यस्येति च इति ईकारलोपः क्व पित्र्यम् इत्यस्मिन् रूपे। नैव अहम् अग्रे आगतः, क्षन्तव्यः। मया अग्रे पठितं, पुनः पृष्ठे गच्छामि। रीङ्कृतः इत्यतः अग्रे पश्यन्तु। अङ्गस्य इति कृतम्, अता विशेष्यते, तदन्तविधिः। सम्यक्। अयं यिङ् इत्यतः यि इत्यनुवर्तते। अकृसार्वधातुकयोः इत्यतः अकृसार्वधातुकयोः इति च्वौ च इति सूत्रञ्च अनुवर्तते। सम्यक्। एतदस्माभिः व्याख्यातृक्रमानुरोधेनापि दृष्टम् अस्तु। पूर्वम् अष्टाध्यायिक्रमानुरोधेन सर्वं दृष्टमासीत्। यद्यपि अष्टाध्यायिक्रमानुरोधेनैव व्याख्यात्रा अपि अनुवृत्त्यादिविचारः उक्तः, परन्तु व्याख्यापङ्क्त्यनुसारम् अधुना दृष्टं भवतु नाम। तर्हि सूत्रार्थः द्रष्टव्यः। किमुच्यते? अकृत् इत्यादिना मूले पश्यन्तु। अकृद्यकारे असार्वधातुके यकारे तत्र अकृद्यकारे असार्वधातुके इति तत्र अकृत् सार्वधातुकयोर्दीर्घः इति खलु उच्यते। तस्मात् खलु सार्वधातुके इत्यस्य अनुवर्तनं स्वीकृतं। क्व पश्यन्तु। सत्यं तत्र निषेधः एव अस्ति। सार्वधातु न कृतसार्वधातुकयोः अकृतसार्वधातुकयोः तत्र नयः सम्बन्धः सार्वधातुक इत्यनेन अपि वर्तते। अतः असार्वधातुके इति अर्थः लभ्यते। अहं तु भ्रान्तः एव जातः आसं। भोः, असार्वधातुके कुतः अनुवृत्तं? सार्वधातुके इत्यस्य अनुवृत्तिः उक्ता, असार्वधातुके इति कथम् इति मम भ्रान्तिः जाता आसीत्। अस्तु, भ्रान्तिः अपगता। अतः किं कथयति? अकृद् यकारे नाम तादृशः यकारः परतः अपेक्षितः यः कृतसंज्ञकः न भवति। कृतसंज्ञा च कृतप्रत्ययानां भवति, सा च अस्माभिः कृदन्तप्रकरणे पठिष्यते। सम्यक्। अपि च किम् उक्तम्? असार्वधातुके यकारे इत्युक्तम्। नाम परतः तादृशः यकारः अपेक्षितः यस्य सार्वधातुकसंज्ञा न भवति। एवं खलु तिंशित् सार्वधातुकम् इत्युच्यते। तद्भिन्नम् आर्धधातुकं शेषः ततः अवशिष्टम् आर्धधातुकसंज्ञकं भवति। लिट् च इत्यपि आर्धधातुकप्रकरणमेव लघुप्रकरणं वर्तते अष्टाध्याय्याम्। अतः भवतु, तदपि अग्रे पठिष्यते। तत्र परतः तादृशः यकारः अपेक्षितः यः तत्र सार्वधातुकसंज्ञकः न भवति। अतः उक्तवान् असार्वधातुके यकारे। तर्हि कीदृशः? एकः तु अकृत्संज्ञकः, अपरश्च असार्वधातुकसंज्ञकः। नाम तस्य कृत्संज्ञा न स्यात्, सार्वधातुकसंज्ञा अपि न स्यात् इत्यर्थः।
अग्रे उच्यते चौ च परे नाम चिप्रत्ययः यदा परे भवति तदा उच्यते ऋदन्तस्य अङ्गस्य रीङ् आदेशः स्यात् नाम ऋदन्तं यदङ्गं तस्य स्थाने रीङ् इति आदेशो भवति इत्यर्थः सम्यक् इति सूत्रार्थः उदाहरणानां सिद्धिं तावत् अग्रिमे पाठे करिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः एवञ्च तद्धितेषु रक्ताद्यर्थकप्रकरणस्य तत्र दशमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः